सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द नारायण अखिलगुरो भगवन्नमस्ते नमस्ते दशकं 19 प्रचेतसां कथा पृतोस्तु नप्ता ऋतोस्तु नप्ता ऋतुधर्मकर्मटः ऋतुधर्मकर्मटः पृतोस्तु नप्ता ऋतोस्तु नप्ता ऋतुधर्मकर्मटः ऋतुधर्मकर्मटः प्राचीनबर्हिर् प्राचीनबर्हिर्युतौ युवतौ शतद्रुतौ शतद्रुतौ प्राचीनबर्हिर् प्राचीनबर्हिर्युतौ युवतौ शतद्रुतौ शतद्रुतौ प्रचेतसो नाम प्रचेतसो नाम सुचेतसः सुतान् सुचेतसः सुतान् प्रचेतसो नाम प्रचेतसो नाम सुचेतसः सुतान् सुचेतसः सुतान् अजीजनत्वत् अजीजनत्वत् करुणाङ्कुरानिव करुणाकुरानिव अजीजनत्वत् अजीजनत्वत् करुणाङ्कुरानिव करुणाकुरानिव पृतोस्तु नप्ता पृथुधर्मकर्मटः ऋतोस्तु नप्ता पृथुधर्मकर्मटः प्राचीनबर्हेर्युवतौ शतद्रुतौ प्राचीनबर्हिर्युवतौ शतद्रुतौ प्रचेतसो नाम सुचेतसः सुतान् प्रचेतसो नाम सुचेतसः सुतान् अजीजनत्वत्करुणाङ्कुरानिव अजीजनत्वत्करुणाङ्कुरानिव पृतोस्तु नप्ता पृथुधर्मकर्मटः प्राचीनबर्हेर्युवतौ शतद्रुतौ प्रचेतसो नाम सुचेतसः सुतान् अजीजनत्वत्करुणाङ्कुरानिव पितुः सिसृक्षा पितुः शुश्रूषा निरतस्य शासनाद् निरतस्य शासनात् पितुः सिसृक्षा पितुः शुश्रूषा निरतस्य शासनाद् निरतस्य शासनात् भवत्तपस्या भवत्तपस्या निरता दशापि ते निरता दशाभिते भवत्तपस्या भवत्तपस्या निरता दशापि ते निरता दशाभिते पयोनिधिम् पयोनिधिं पश्चिममेत्य तत्तटे पश्चिममेद्य तत्तटे पयोनिधिम् पयोनिधिं पश्चिममेत्य तत्तटे पश्चिममेद्य तत्तटे सरोवरं सन्द सरोवरं सन्द दृशोर्मनोहरम् दृशोर्मनोहरम् सरोवरं सन्द सरोवरं सन्द दृशोर्मनोहरम् दृशोर्मनोहरम् पितुः सिसृक्षा निरतस्य शासनाद् पितुः शुश्रूषा निरतस्य शासनात् भवत्तपस्या निरता दशापि ते भवत्तपस्या निरता दशाभिते पयोनिधिं पश्चिममेत्य तत्तटे पयोनिधिं पश्चिममेद्य तत्तटे सरोवरं सन्ददृशोर्मनोहरम् सरोवरं सन्ददृशोर्मनोहरम् पितुः सिसृक्षा निरतस्य शासनाद् भवत्तपस्या निरता दशापि ते पयोनिधिं पश्चिममेत्य तत्तटे
सरोवरं सन्ददृशोर्मनोहरं तदा भवत्तीर्थ तदा भवत्तीर्थ इदं समागतो इदं समागतो तदा भवत्तीर्थ तदा भवत्तीर्थ इदं समागतो इदं समागतो भवो भवत्सेवक भवो भवत्सेवक दर्शनादृतः दर्शनादृतः भवो भवत्सेवक भवो भवत्सेवक दर्शनादृतः दर्शनादृतः प्रकाशमासाद्य प्रकाशमासाद्य पुरः प्रचेतसाम् पुरः प्रचेतसाम् प्रकाशमासाद्य प्रकाशमासाद्य पुरः प्रचेतसाम् पुरः प्रचेतसाम् उपादिशद्भक्त उपादिशद्भक्त तमस्तवस्तवम् तमस्तवस्त्वम् उपादिशद्भक्त उपादिशद्भक्त तमस्तवस्तवम् तमस्तवस्त्वम् तदा भवत्तीर्थमिदं समागतो तथा भवत्तीर्थमिदं समागतो भवो भवत्सेवकदर्शनादृतः भवो भवत्सेवकदर्शनादृतः प्रकाशमासाद्य पुरः प्रचेतसाम् प्रकाशमासाद्य पुरः प्रचेतसाम् उपादिशद्भक्ततमस्तवस्तवम् उपादिशद्भक्ततमस्तवस्त्वम् तदा भवत्तीर्थमिदं समागतो भवो भवत्सेवकदर्शनादृतः प्रकाशमासाद्य पुरः प्रचेतसाम् उपादिशद्भक्ततमस्तवस्तवम् स्तवं जपन्तम् तवं जपन्तम् अमीजलान्तरे अमीजलान्तरे स्तवं जपन्तम् स्तवं जपन्तम् अमीजलान्तरे अमीजलान्तरे भवन्तमासे भवन्तमासे विशतायुतं समाः विशतायुतं समाः भवन्तमासे भवन्तमासे विशतायुतं समाः विशतायुतं समाः भवत्सुखास्वाद भवत्सुखास्वाद रसादमीष्वियान् रसादमीष्वियान् भवत्सुखास्वाद भवत्सुखास्वाद रसादमीष्वियान् रसादमीष्वियान् बभूव कालो बभूव कालो ध्रुववन्न शीघ्रता ध्रुववन्न शीघ्रता बभूव कालो बभूव कालो ध्रुववन्न शीघ्रता ध्रुववन्न शीघ्रता स्तवं जपन्तम् अमीजलान्तरे तवं जपन्तम् अमीजलान्तरे भवन्तमासे विशतायुतं समाः भवन्तमासे विशतायुतं समाः भवत्सुखास्वादरसादमीष्वियान् भवत्सुखास्वादरसातमीष्वियान् बभूव कालो ध्रुववन्न शीघ्रता बभूव कालो ध्रुववन्न शीघ्रता स्तवं जपन्तम् अमीजलान्तरे भवन्तमासे विशतायुतं समाः भवत्सुखास्वादरसादमीष्वियान् बभूव कालो ध्रुववन्न शीघ्रता तपोभिरेषा
तपोभिरेषां मतिमात्रवर्धिभिः अतिमात्रवर्धिभिः तपोभिरेषा तपोभिरेषा मतिमात्रवर्षिभिः मतिमात्रवर्षिभिः सयज्ञहिंसा सयज्ञहिंसा निरतोऽपि पावितः निरतोऽपि पावितः सयज्ञहिंसा सयज्ञहिंसा निरतोऽपि पावितः निरतोऽपि पावितः पितापि तेषां पितापि तेषां गृहयातनारद गृहयातनारत पितापि तेषां पितापि तेषां गृहयातनारद गृहयातनारत प्रदर्शितात्मा प्रदर्शितात्मा भवदात्मतां ययौ भवतात्मदाम्ययौ प्रदर्शितात्मा प्रदर्शितात्मा भवदात्मतां ययौ भवतात्मताम्ययौ तपोभिरेषा मतिमात्रवर्धिभिः तपोभिरेषामतिमात्रवर्धिभिः सयज्ञहिंसा निरतोऽपि पावितः सयज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारद पितापि तेषां गृहयातनारत प्रदर्शितात्मा भवदात्मतां ययौ प्रदर्शितात्मा भवतां मदाम्ययौ तपोभिरेषा मतिमात्रवर्धिभिः सयज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारद प्रदर्शितात्मा भवदात्मतां ययौ कृपाबलेनैव कृपाबलेनैव पुरः प्रचेतसाम् पुरप्रचेतसां कृपाबलेनैव कृपाबलेनैव पुरः प्रचेतसाम् पुरप्रचेतसां प्रकाशमागाः प्रकाशमागा पतगेन्द्रवाहनः पतकेन्द्रवाहनः प्रकाशमागाः प्रकाशमागा पतगेन्द्रवाहनः पतकेन्द्रवाहनः विराजिचक्रादि विराजिचक्रादि वरायुधांशुभिः वरायुतांशुभिः विराजिचक्रादि विराजिचक्रादि वरायुधांशुभिः वरायुतांशुभिः भुजाभिरष्टाभि भुजाभिरष्टाभि रुदञ्चितद्युतिः रुदञ्चितद्युतिः भुजाभिरष्टाभि भुजाभिरष्टाभि रुदञ्चितद्युतिः रुदञ्चितद्युतिः कृपाबलेनैव पुरः प्रचेतसाम् कृपाबलेनैव पुरप्रचेतसां प्रकाशमागाः पतगेन्द्रवाहनः प्रकाशमागाः पतकेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः विराजिचक्रादिवरायुतांशुभिः भुजाभिरष्टाभिरुदञ्चितद्युतिः भुजाभिरष्टाभिरुदञ्चितद्युतिः कृपाबलेनैव पुरः प्रचेतसाम् प्रकाशमागाः पतगेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिरुदञ्चितद्युतिः
प्रचेतसां तावद् प्रचेतसां तावद् याचतामपि याचतामपि प्रचेतसां तावद् प्रचेतसां तावद् याचतामपि याचतामपि त्वमेव कारुण्य त्वमेव कारुण्य भराद्वरानदाः वरात्परानताः त्वमेव कारुण्य त्वमेव कारुण्य भराद्वरानदाः वरात्परानताः भवद्विचिन्तापि भवद्विचिन्तापि शिवाय देहिनां शिवाय देहिनां भवद्विचिन्तापि भवद्विचिन्तापि शिवाय देहिनां शिवाय देहिनां भवत्वसौ रुद्र भवद्वसौ रुद्र नुतिश्च कामदा नुतिश्च कामदा भवद्वसौ रुद्र भवद्वसौ रुद्र नुतिश्च कामदा नुतिश्च कामदा प्रचेतसां तावदयाचतामपि प्रचेतसां तावदया च तामपि त्वमेव कारुण्यभराद्वरानदाः त्वमेव कारुण्यभरात्परानताः भवद्विचिन्तापि शिवाय देहिनां भवद्विचिन्ताभि शिवाय देहिनां भवत्वसौ रुद्रनुतिश्च कामदा भवद्वसौ नुतिश्च कामदा प्रचेतसा वदयाचतामपि त्वमेव कारुण्यभराद्वरानदाः भवद्विचिन्तापि शिवाय देहिनां भवद्वसौ रुद्रनुतेश्च कामदा अवाप्यकान्ताम् अवाप्यकान्तां तनयां महीरुहाम् तनयां महीरुहाम् अवाप्यकान्ताम् अवाप्यकान्तां तनयां महीरुहाम् तनयां महीरुहां तया रमध्वम् दयारमत्वं दशलक्षवत्साम् दशलक्षवत्सां तया रमध्वम् दयारमत्वं दशलक्षवत्साम् दशलक्षवत्सां स्तुतोऽस्तु दक्षो स्तुतोऽस्तु दक्षो ननु तत्क्षणाच्च माम् ननु तत्क्षणाच्च मां स्तुतोऽस्तु दक्षो स्तुतोऽस्तु दक्षो ननु तत्क्षणाच्च माम् ननु तत्क्षणाच्च मां प्रयास्यथेति प्रयास्यतेति न्यगदो मुदैतान् न्यगदो मुदैवतान् प्रयास्यति प्रयास्यतेति न्यगदो मुदैवतान् न्यगदो मुदैवतान् अवाप्यकान्तां तनयां महीरुहाम् अवाप्यकान्तां तनया महीरुहां तया रमध्वं दशलक्षवत्साम् दयारमत्वं दशलक्षवत्सां सुतोऽस्तु दक्षो ननु तत्क्षणाच्च माम् सुतोऽस्तु दक्षो ननु तत्क्षणाच्च मां प्रयास्यथेति न्यगदो मुदैवतान् प्रयास्यतेति न्यगदो मुदैवतान् अवाप्यकान्तां तनयां महीरुहां तया रमध्वं दशलक्षवत्साम् सुतोऽस्तु दक्षो ननु तत्क्षणाच्च माम् प्रयास्यथेति न्यगदो मुदैवतान्
ततश्च ते भूत ततश्च ते भूत लरोधिनस्तरून् लरोदिनस्तरून् ततश्च ते भूत ततश्च ते भूत लरोधिनस्तरून् लरोदिनस्तरून् क्रुधा दहन्तो कृता दहन्तो द्रुहिणेन वारिताः द्रुहिणेन वारिताः क्रुधा दहन्तो कृता दहन्तो द्रुहिणेन वारिताः द्रुहिणेन वारिताः द्रुमैश्च दत्ताम् द्रुमैश्च दत्तां तनयामवाप्यताम् तनयामवाप्यताम् द्रुमैश्च दत्ताम् द्रुमैश्च दत्तां तनयामवाप्यताम् तनयामवाप्यताम् त्वदुक्तकालम् त्वदुक्तकालम् सुखिनोभिरेमिरे सुखिनो बिरेमिरे त्वदुक्तकालम् त्वदुक्तकालम् सुखिनोभिरेमिरे सुखिनो बिरेमिरे ततश्च ते भूतलरोधिनस्तरून् ततश्च ते भूत लरोदिनस्तरून् क्रुधा दहन्तो द्रुहिणेन वारिताः कृता दहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तां तनयामवाप्यताम् द्रुमैश्च दत्तां तनयामवाप्यताम् त्वदुक्तकालं सुखिनोभिरेमिरे त्वदुक्तकालं सुखिनो बिरेमिरे ततश्च ते भूतलरोधिनस्तरून् क्रुधा दहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तां तनयामवाप्यताम् त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च अवाप्य दक्षं च सुतं कृताध्वराः सुतं कृतात्वराः अवाप्य दक्षं च अवाप्य दक्षं च सुतं कृताध्वराः सुतं कृतात्वराः प्रचेतसो नारद प्रचेतसो नारद लब्धया धिया लब्धया धिया प्रचेतसो नारद प्रचेतसो नारद लब्धया धिया लब्धया धिया अवापरानन्द अवापरानन्द पदं तथा विधः अतं तथावितः अवापरानन्द अवापरानन्द पदं तथा विधः पदं तथावितः त्वमीशवाता त्वमीशवाता लयनाथ पाहि माम् लयनाद पाहि माम् त्वमीशवाता त्वमीशवाता लयनाथ पाहि माम् लयनाद पाहि माम् अवाप्य च सुतं कृताध्वराः अवाप्य दक्षं च सुतं कृतात्वराः प्रचेतसो नारदलब्धया धिया प्रचेतसो नारदलब्धया धिया पदं तथा विधः अवापरानन्दपदं तथावितः त्वमीशवाता लयनाथ पाहि माम् त्वमीशवाता लयनाद पाहि माम् अवाप्य सुतं कृताध्वराः प्रचेतसो नारदलब्धया धिया अवापरानन्दपदं तथा विदः त्वमीशवाता लयनाथ पाहि माम्
सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द श्रीगुरुवायूरप्पा चरणम्